ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपेस्तु तैरपि विभासि जतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो। न सदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो। नोपासितमदमपास्य मया महान्त तीर्थानि चास्तिकधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम